समालोचनं कुर्वन्ति तत्तु राष्ट्रस्य शुभोदयः इति वयं भावयामः। यदि ब्राह्मणाः संघटिताः भवेयुः समस्तलोककल्याणं भविष्यति। यदि ब्राह्मणाः न संघटिताः तत् लोकस्य अनिष्टं भवति। अतः ब्राह्मण संघटन लोकहिताय लोकसेवायै ब्राह्मणाः सर्वदा स्वजाति प्रेम न कुर्वन्ति, परजाति प्रेम कुर्वन्ति। सर्वेषां हितार्थं सर्वदा प्रयत्नं कुर्वन्ति। अत एव प्रार्थना समये पूजा समये गोब्राह्मण हिताय स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु इति प्रार्थना। केचन जनाः संशयं कुर्वन्ति, गोब्राह्मणेभ्यः शुभम् अस्तु इति संकुचित भावना, केवलं ब्राह्मणानां शुभं भवतु इति ब्राह्मणाः एवं संकुचित भावनया प्रार्थनां कुर्वन्ति इति आक्षेपं केचन कुर्वन्ति। परन्तु तादृश आक्षेपस्य उत्तरार्धे एव वर्तते। ब्राह्मणानां शुभं भवतु कारणं लोकाः समस्ताः सुखिनो भवन्तु। यदि ब्राह्मणाः शुभावहाः भवन्ति समस्तलोक शुभः भवति इति। अतः लोक कल्याणार्थं ब्राह्मण संघटन अत्यन्तम् आवश्यकम्। वयं सर्वदा देवसमीपे प्रार्थनां कुर्मः, आरोग्यं ददातु, अस्माकम् आरोग्यं भवतु। तत् प्रार्थनया विशेष प्रार्थना डाक्टर् जनानां वैद्यजनानाम् आरोग्यं भवति इति प्रार्थना भवति। तत् श्रेष्ठा प्रार्थना। यदि वैद्यजनाः आरोग्यपूर्णाः भवन्ति सर्वे जनाः आरोग्यपूर्णाः भवन्ति। अतः श्रेष्ठ प्रार्थना अस्माकम् आरोग्य प्रार्थना न, परन्तु वैद्यजनानाम् आरोग्यं भवतु। एवं समस्तलोककल्याणार्थं ब्राह्मणानां शुभं भवतु इति प्रार्थना लोककल्याणं वर्तते। अतः ब्राह्मणाः सर्वदा लोकहितार्थं तत्र दीक्षिताः जनाः सन्ति। तादृश ब्राह्मणसंघटनया लोकसंघटना भवति इति अस्माभिः एवं चिन्त्यते। अत एव लोकहितार्थं ब्राह्मणवर्गः सर्वदा नेतृत्वं स्वातन्त्र्यसमये अन्यसमये च ब्राह्मणजनाः तदर्थं त्यागं बहु कृतवन्तः। अतः ब्राह्मण जातिः लोकहितार्थं त्यागार्थं प्रसिद्धा वर्तते, सर्वदा त्यागः। तदनन्तरं ब्राह्मण समुदायः प्रामाणिकतया इत्यर्थं ब्राह्मण समुदायः वर्तते। इतिहासे यत्र यत्र प्रामाणिकता वर्तते तत्र ब्राह्मणो वर्तते। अतः श्रीकृष्णः रुक्मिणी च एवं घोषितवती। रुक्मिणी श्रीकृष्णार्थं लव लेटर प्रेषयति, प्रेमपत्रं। तदानीं प्रेमपत्र प्रेषणार्थं कस्य हस्ते प्रेमपत्रस्य दानं करणीयम् इति विचिन्त्य ब्राह्मणसमीपे प्रेमपत्रं ददाति, कृष्णाय ददाति। रुक्मिणी चेति यदि ब्राह्मणहस्ते प्रेमपत्रं दीयते ब्राह्मणः न कान्फिडेन्शियल्, अतीव प्रामाणिकः। अतः
पठतु इति यदि आदेशः भवति ब्राह्मणः प्रामाणिकः अतः प्रेमपत्रं न पठति अतः तदर्थं ब्राह्मणसमीपे रुक्मिणीदेवी श्रीकृष्णस्य प्रेषयति एवं सर्वत्र इतिहासेषु यत्र यत्र प्रामाणिकता तत्र तत्र ब्राह्मण्यम् इति प्रसिद्धं वर्तते अतः ब्राह्मणजनः प्रवृत्तिः प्रामाणिकप्रवृत्तिः एवं त्यागबुद्धिः सर्वत्र त्यागगुणः प्रामाणिकता एवं सेवा एतत् सर्वं ब्राह्मण्यं कथ्यते अतः यदि ब्राह्मणजनाः सङ्घटिताः सेवा कार्यं बहु भवति एवं त्यागकार्यं भवति प्रामाणिकता च अतः ब्राह्मण संघटन अत्यन्तम् आवश्यकम्